नमो भवद्भ्यः सुहृद्भ्यः। एतत् गोष्पदक्षेत्रे विराजमानं श्री गायत्री ध्यानमन्दिरं। दिनत्रयात् पूर्वमेव एतत् क्षेत्रं भवतां कृते दर्शितमभूत्। इदानीं पुनः अस्य क्षेत्रस्य दर्शने कारणमेकमस्ति। किं तदिति चेत् दिनत्रयात् पूर्वं गोदावरी जलं किञ्चिदेव गोष्पदक्षेत्रे प्रविष्टं। तत् प्रायः भवन्तः सर्वे पश्यन्तः अभूवन्निति अहं मन्ये। इदानीं तु पूर्वदिनत्रयादपि अधिकतया जलं गोष्पदक्षेत्रे प्रविश्य अस्माकं मन्दिरात् पुरतः प्रवहदस्ति एतत् गोदावरी जलम्। अतः एतत् सर्वम् एकवारं भवतां कृते दर्शयितुं मम तावत् एतावान् प्रयत्नः। पश्यन्तु, इदानीं गोदावरी प्रवहति अस्माकं मन्दिरस्य पुरतः एव। एतत् सर्वं गोदावरी जलमेव, साक्षात् नदीतः आगत्य एवं प्रवहति गोदावरी जलं। पश्यन्तु, तत्र श्री गायत्री ध्यानमन्दिरं, तत्र तु गोदावरी जलम्। एवं पश्यन्तु। अत्र सर्वत्रापि गोदावरी जलेनैव समाक्रान्तमस्ति एतत् क्षेत्रम्। दिनत्रयात् पूर्वं तत्र यत् मन्दिरं दृश्यते गोदावरी मातुः, तत्रैव किञ्चिदिव जलं दृष्टम् अस्माभिः। ततोपि पुरतः आगतं वा तथा वा भवतु, इदानीं तु प्रभूततया जलं प्रवहति अत्र। अत्र गोदावर्याः शोभां वर्णयितुं वयं कथं समर्थाः भवेम। वस्तुतः गोदावरी जलं स्वच्छवर्णतया भवति, अर्थात् जलस्य प्रकृत्या यः वर्णः भवति स एव वर्णः गोदावर्याः अपि। किन्तु इदानीं गोदावरी जले रक्तिमा दृश्यते खलु। किम् एवमपि गोदावरी सौन्दर्ययुक्ता वा इत्येव भवतां प्रश्नः भवेत्। तथाप्यहम् उत्तरं ददामि, इदानीमपि गोदावरी सौन्दर्यवती एव। अत्र तु कालिदासस्य एकः श्लोकः मम स्मरणपथे आयाति। सरसिजमनुविद्धं शैवलेनापि रम्यं मलिनमपि हिमांशोर्लक्ष्मलक्ष्मीं तनोति इयमधिकमनोज्ञा वल्कलेनापि तन्वी किमिव हि मधुराणां मण्डनं नाकृतीनां। मधुराणाम् आकृतीनां किं मण्डनं न इति कालिदासेन अभिज्ञानशाकुन्तले वर्णितमभूत् खलु। एवमेव गोदावरी नित्यमधुरदर्शना एव, मधुरतरदर्शना। अत्र सौन्दर्यं सहजत एव भाति। कुत इति चेत् साक्षात् ईश्वर जटाजूटतः आयाति इत्येव कारणम्। तत्र दुष्यन्तेन शकुन्तला वर्णिता एवं। सरसिजमनुविद्धं शैवलेनापि रम्यं। शैवलेन अनुविद्धमपि सरसिजं रम्यमेव खलु।
एवं रक्तिम्ना परियुक्तमपि गोदावरीजलं सौन्दर्ययुक्तमेव भवति। अतः गोदावरी नित्यसौन्दर्यवती, नित्यसौभाग्यवती, सौभाग्यदा, भाग्यदा, यशोदा, अनेक देवतोपेते भाग्यदे भाग्यदेवते मज्जनेः पावनं कर्तुं गौतमीत्वमिहागता, पापापहरणं मे स्यात् पुण्योपहरणं तथा, तदर्थं त्वयि गाहेहं गोदावर्यासु पालय इति श्लोकद्वयं मया व्यरचि। एवं यदा तु अहं गोदावर्यां स्नानं करोमि, स्नानात् पूर्वम् एतत् श्लोकद्वयं पठित्वा गोदावरीं नमस्कृत्य अहं गाहमानः अस्मि गोदावरी जले। अस्याः गोदावर्याः उपरि अर्थात् गोदावरीम् उद्दिश्य मया एकं काव्यं व्यरचि, गोदावरी पदतरङ्गिणी इति। तस्य काव्यस्य आदिमः श्लोकः अयम्: उद्घाटयामि मम हृन्नितरां त्वदीयवागात्मवारिलहरी परिशुद्धतायै, गोदावरी प्रहितकान्तिरसि स्वयं मे त्वत्सन्नुतौ वरवचस्करताञ्च देहि। हे गोदावरी, वागात्मवारिलहरी परिशुद्धतायै मम हृत् उद्घाटयामि, स्वयं प्रहितकान्तिरसि त्वत्सन्नुतौ मम मे वरवचस्करताञ्च देहि। मम हृत् उद्घाटयामि। किमर्थम् उद्घाटयामि? वागात्मवारिलहरी, वाग्रूपः यः प्रवाहः वर्तते, वाग्रूपः यः वारिप्रवाहः, इदानीं गोदावरी वारिप्रवाहः मम हृदये वाग्रूपः एव इति भावना। एवं वागात्मवारिलहरी परिशुद्धतायै, वाग्रूप वारिजलप्रवाहेण मम हृदयस्य शुद्धिः यथा भवति, तथा मम हृदयं भवितुम् अहं मम हृदयम् उद्घाटयामि। यदा उद्घाटयामि तदा मम हृदये वागात्मवारिलहरी प्रविशति इति मम भावः। गोदावरी प्रहितकान्तिरसि, सहजतया महिमानम् अन्तः प्रवेश्य उपरि केवलं जलरूपेण प्रवहति भवति। यदा तु भक्त्या यः कश्चित् भक्तः स्नानं करोति अस्मिन् जले, तदा तु महिम्नैव सः विराजमानो भवति, गोदावरी महिम्नैव विराजमानो भवति। सः वाग्मी भवति, यशस्वी भवति, एवं दीर्घायुष्मान् अपि भवति। तादृशः भावः मम गोदावर्याम् अस्ति। सर्वासु नदीषु गंगा प्रथमा उत्तमा इति कथयन्ति, तथापि वृद्धाः एव कथयन्ति महान्तः, गोदावरी नाम वृद्धगंगा इति। गंगातः अपि गोदावरी शिवजटाजूटात् साक्षात् आगता, गौतममहर्षेः तपःप्रभावात् इयं गोदावरी नासिकात्र्यम्बकेश्वरतः प्रवाहस्य आरम्भं कृत्वा एवं सर्वत्र क्षेत्राणि तत्र पावयन्ती इयं नदी अस्मिन् गोष्पदक्षेत्रे अपि प्रविष्टा अस्ति। कदाचित् इयं गोदावरी मन्दिरेष्वपि प्रविशति। इदानीं तथा नैव, मन्दिरेभ्यः पुरतः एव इयं गोदावरी प्रवहति अस्ति। मन्दिरेषु यदा प्रविष्टा अस्ति, तदा तु मन्दिरे
याः मूर्तयः मूलमूर्तयः भवन्ति ताः मूर्तिः अपि स्वस्य जले स्थापयति गोदावरी। एवं मन्दिराणां पवित्रता, मन्दिरस्थमूर्तीनामपि शक्तिमत्ता अस्याः गोदावर्याः जलेनैव सम्पाद्यते खलु। इदानीम् अस्माकं गायत्रीमन्दिरस्य पुरतः गोदावर्याः जलप्रवाहः परिदृश्यते। एवं मन्दिरस्य उपरि गोदावरी कथं दृश्यते इत्यपि अहं दर्शयामि। भवताम् अत्र वीडियो मध्ये आदरः वर्तते तर्हि व्याख्यारूपेण तत्र कामेण्ट् कुर्वन्तु व्याख्यापेटिकायाम्, अर्थात् कामेण्ट् बाक्स् मध्ये। एवम् इच्छासङ्केतमपि ददतु तत्र, अर्थात् लैक् कुर्वन्तु। एवं सर्वेषां सहृदयानां कृते एतत् प्रसारयन्तु, अर्थात् शेर् कुर्वन्तु। इदानीं वयं गायत्रीमन्दिरं प्रविशामः। मन्दिरं नाम मन्दिरस्य अधोभागः। एवं शनैः शनैः सोपानानि अधिरुह्य गायत्रीमन्दिरं वयं गच्छेम। अत्र एवं सोपानानि भवन्ति। अत्र उपरि अधस्तात् उपरि एवं आगच्छेम। अनन्तरम् अत्र किञ्चित् कालं स्थित्वा पुनः इतः उपरि अधिरोहणाय अस्माकम् अवकाशः भवति। अत्र पश्यन्तु गायत्रीमन्दिरस्य अधोभागः। तत् सांस्कृतिकमण्डपम् अस्ति। तदपि किञ्चित् दर्शयित्वा उपरि आनेष्यामि भवतः सर्वान्। पश्यन्तु, सौभाग्यमण्डपम् एतत्। अत्र सांस्कृतिककार्यक्रमाः प्रचलन्ति, वैदिककार्यक्रमाः चलन्ति अन्तः। इदानीं द्वारं नोद्घाटितम्, अतः अन्तः दर्शयितुं न शक्नोमि। एतत् श्रीकला आर्षविज्ञान ट्रस्ट् एवं हंसध्वनि चारिटबल् ट्रस्ट् इति द्वयोः संस्थयोः कार्यालयः। इदानीं मन्दिरं परितः गोदावरी प्रवाहः वर्तते इति भवन्तः एव स्वयं द्रष्टुं शक्नुवन्ति। अत्र पश्यन्तु, मन्दिरस्य पश्चाद्भागः अयम्। अत्रापि गोदावरी प्रवाहः परिदृश्यते खलु। एवं गोदावरीजलं गोष्पदक्षेत्रं, गोदावरीजलेन गोष्पदक्षेत्रं समाक्रान्तम् अभवत्। अत्र ये केचन कार्यक्रमान् कर्तुं शक्नुवन्ति। अधोभागे यत् सौभाग्यमण्डपं वर्तते तस्मिन् मण्डपे अत्र संस्थाद्वारा ये नियमाः उपस्थापिताः तान् नियमान् अनुसृत्य ये केचन अत्र शुभकार्यक्रमान् वा सांस्कृतिककार्यक्रमान् वा अत्र कर्तुं शक्नुवन्ति। एवं पश्यन्तु, मन्दिरस्य उपरि भागः, गायत्रीध्यानमन्दिरस्य उपरि भागः अयम्। इतः गोदावरी कथं दृश्यते इति भवन्तः एव वदन्तु। सुन्दरतया दृश्यते खलु। गोदावर्यै नमो नमः। नदीषु सुन्दरा काचित् नदी श्री गोदावरी।
वयं गायत्रीमन्दिरस्य अन्तः प्रविशन्तः स्मः। इदानीम् अत्र परिदृश्यते श्रीकला आर्षविज्ञान ट्रस्ट इत्यस्याः संस्थायाः लोगो अर्थात् संस्था संकेतमेतत् श्रीकला आर्षविज्ञान ट्रस्ट। पुनः एकवारं पश्यन्तु, स्पष्टतया भासते। मन्दिरस्य अन्तः महामण्डपः अयम्। अस्मिन् मण्डपे बहवः अनुष्ठानकार्यक्रमाः चलन्ति। एवं कदाचित् सङ्गीतकार्यक्रमाः अपि अत्र प्रचलन्त्येव। विशालतया भवति खलु। इदं मण्डपम्। अत्र श्रीकला आर्षविज्ञान ट्रस्ट इति इमां संस्थां स्थापितवन्तः 2003 मध्ये महात्मानः अस्मत्पितृचरणाः समदर्शनसुतपस्वी निगमागमाभिज्ञ आगमज्युमणिः इति बिरुदाङ्किताः ब्रह्मश्री यनमण्ड्र वेणुगोपालशास्त्रिवर्याः श्रीयानन्दनाथगुरुवर्याः। तत्र उभयोः पार्श्वयोः आवां सोदरौ एकत्र अहं परिदृश्ये, अन्यत्र मम अनुजः आगमाभिज्ञ, सः ज्योतिषशास्त्रवित् आगमशास्त्रवित्, स्वयं बहून् यागान् कर्तुं समर्थः कुर्वन्नस्ति सम्प्रत्यपि। यनमण्ड्र सुब्रह्मण्य शर्मा इति तस्य नाम। अहं श्रीनिवास शर्मा इति अत्र परिदृश्यमानः खलु। एवं मन्दिरत्रयं भवति। इदानीं पिहितं मन्दिरत्रयमपि। प्रथममन्दिरं लक्ष्मीगणपतेः मन्दिरं, द्वितीयमन्दिरं मध्यमन्दिरं यदस्ति तत् मरकतगायत्री मूर्तेः मन्दिरं, तृतीयमन्दिरं यदस्ति तत् स्फटिकमय चन्द्रमौळीश्वरस्वामिनः मन्दिरं। पुनः एतन् मन्दिरत्रयं पृथक् अहं दर्शयिष्यामि। एतत् मन्दिरम्। एवं मन्दिरात् बहिः वयं गन्तुं शक्नुमः। ततः गोदावरीं द्रष्टुं शक्नुमः। गोदावरीं क्षिप्रं गत्वा स्नानं कर्तुमपि, यदा कदाचित् स्नानं कर्तुमपि अस्माकम् अवसरः भवति। पश्यन्तु। मया संगृहीतेन अनेन वीडियो माध्यमेन अहं भवतः सर्वान् रञ्जयामि इति अहं भावयामि। यद्येवं तर्हि भवन्तः स्पन्दन्ताम्। एवं मम यदस्ति सुरभाषाकौमुदी इति ఛానల్, तस्य ఛానల్ अभिवृद्ध्यै सब्स्क्रैबर्स् रूपेण सर्वान् अत्र प्रवेशयन्तु इति अहं प्रार्थयामि। नमो वः सुहृदः, नमो वः सुहृद्भ्यः, नमाम्यहं सुहृदः सर्वान् भवतः।